वैष्णवीं भद्रां षड्भुजां च चतुर्मुखाम् त्रिनेत्रां च त्रिशूलां च पद्मचक्र गदाधराम् पीताम्बरधरां देवीं नानालङ्कारभूषिताम् तेजः पुञ्जधरां श्रेष्ठां ध्यायात् बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययम् विष्णुमानन्द मध्यस्थं ॐ भी क्लीं अमृतानन्द भद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदाम् शक्तिमालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदाशुभकारिणि ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओङ्कारम् विष्णुमव्ययम् सिद्धिलक्ष्मी परालक्ष्मी लक्ष्मी परा लक्ष्म्यलक्ष्मी नमोऽस्तु ते सूर्यकोटिप्रतीकाशम् चन्द्रकोटिसमप्रभम् तन्मध्ये निकरे सूक्ष्मम् ब्रह्मरूप व्यवस्थितम् क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूले दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे लक्ष्मीर्द्वादशे ललितात्मिका एतत्स्तोत्रम् पठन्तस्त्वाम् स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्याविचारणा एकमासम् का द्विमासम् वा त्रिमासम् च चतुर्थकम् पञ्चमासम् च षण्मासम् त्रिकालम् यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःखदरिद्राभयपीडि अताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशरः अलक्ष्मीर्लभते लक्ष्मीमप्रुतः पुत्रमुत्तमम् धन्यम् यशस्य मायुष्यम् चौरभयेषु च शाकिनीभूतवेताल पातके, राजद्वारे महाघोरे रिपु संकटे सभास्थाने स्मसाने चकारागे सिद्धि अशेषभयसम्प्राप्तौ जपे जपेन्नरः ईश्वरेण कृतम् स्तोत्रम् प्राणिनाम् हितकारणमा स्तुवन्ति ब्राह्मणा नित्यम् दारिद्र्यम् न च वर्धते या श्रीः पद्मवने कदम्ब शिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च चा युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्र भवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला वैष्णवीम् भद्रां षड्भुजां च चतुर्मुखाम् त्रिनेत्रां च त्रिशूलां च पद्मचक्र गदाधराम् पीताम्बरधरां देवीं नानालङ्कारभूषिताम् तेजः पुञ्जधरां श्रेष्ठां ध्यायात् बालकुमारिकाम् ओङ्कार विष्णोर्हृदयमव्ययम् विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्द भद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दिनी तेजःप्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओङ्कारम् विष्णुमव्ययम् सिद्धिलक्ष्मीपरा लक्ष्मी, लक्ष्मी लक्ष्म्यलक्ष्मीनमोऽस्तु ते सूर्यकोटिप्रतीकाशम् चन्द्रकोटिसमप्रभम् तन्मध्ये निकरे सूक्ष्मम् ब्रह्मरूपव्यवस्थितम् ओङ्कार परमानन्दम् क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूले दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका ये, ये तत्स्तोत्रम् पठन्तस्त्वाम् स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्याविचारणा एकमासम् का द्विमासम् वा त्रिमासम् च चतुर्थकम् पञ्चमासम् च षण्मासम् त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःखदरिद्राभयपीडि अः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशकः अलक्ष्मीर्लभते लक्ष्मीमप्रुतः पुत्रमुत्तमम् धन्यं यशस्य मायुष्यम् चौरभयेषु च सर्वव्याधिनि पातके, राजद्वारे महाघोरे संग्रामे रिपुसंकटे सभास्थाने स्मसाने चकारागे हारिबन्धने अशेषभय सम्प्राप्तौ सिद्धिलक्ष्मीम् जपे नरः ईश्वरेण कृतम् स्तोत्रम् प्राणिनाम् हितकारणम् स्तुवन्ति ब्राह्मणा नित्यम् दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्ब शिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च चा युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्रभवनि गङ्गातटे गोकुले सास्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखाम् त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधराम् पीताम्बरधराम् देवीम् नानालङ्कारभूषिताम् तेजः पुञ्जधरां श्रेष्ठां ध्यायाद् बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययम् ह्रीङ्कार बीजरूपिणी ॐ क्लीं भद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकारब्रह्मरूपेण ओङ्कारं विष्णुमव्ययम् सिद्धिलक्ष्मी परा लक्ष्मी लक्ष्म्यलक्ष्मीनमोऽस्तु ते सूर्यकोटिप्रतीकाशम् चन्द्रकोटिसमप्रभम् तन्मध्ये निकरे सूक्ष्मम् ब्रह्मरूपव्यवस्थितम् ओङ्कार परमानन्दम् क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूले दशमे देवदेवता एकादशे सिद्धि लक्ष्मीर्द्वादशे ललितात्मिका एतत्स्तोत्रम् पठन्तस्त्वाम् स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्याविचारणा एकमासम् द्विमासम् वा त्रिमासम् च चतुर्थकम् पञ्चमासम् च षण्मासम् त्रिकालम् यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःखदरिद्राभयपीडि अः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीमपृतः पुत्रमुत्तमम् धन्यम् यशस्य मायुष्यम् चौरभयेषु च भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे सङ्ग्रामे रिपुसङ्कटे सभास्थाने च चकारागे हारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीम् जपेन्नरः ईश्वरेण कृतम् स्तोत्रम् प्राणिनाम् हितकारणम् स्तुवन्ति ब्राह्मणा नित्यम् दारिद्र्यम् न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च चा युगले यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्र भवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला